ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्तिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतरान् पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायकृतिनः प्रत्ययाथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य उणादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य पञ्चमस्य पादस्य द्वितीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् द्वितीये पाठे सर्वादौ अस्माभिः सूत्रं यत् पठितं तद् क्रियादिभ्यः संज्ञायां वुन् इति। क्रियादिगणे पठितेभ्यः धातुभ्यः संज्ञायां गम्यमानायां वुन् इति प्रत्ययः भवति। करकः करका, कटकः नरकं, नरकः नरको, नारकः नरकः नारकः, सरकं कोरकः कोरकम् इत्यादीनि उदाहरणानि अत्र साधितानि। अर्थचिन्तनमपि कृतमेव। ततः चीकयेराद्यन्तविपर्ययश्च इति सूत्रं पठितं। तत्र संज्ञायां चीकधातोः वुन् इति प्रत्ययः भवति। धातोः च आद्यस्य अन्त्यस्य च वर्णस्य विपर्ययः भवति। आद्यस्य स्थाने अन्त्यः आयाति, अन्त्यस्य स्थाने आद्यः आयाति। कीचको वंशभेदः इति रूपम् अस्माभिः उन्नन्तं साधितं। ततः पचिमच्योरिच्चोपधायाः इति अग्रिमं सूत्रं पठितं। पच् मच् आभ्यां धातुभ्यां वुन् इति प्रत्ययः भवति। धातोः उपधायाः इदादेशश्च भवति। पेचकः मेचकः इति रूपद्वयं सिद्ध्यति। ततः जनेररष्ठ च इति अग्रिमं सूत्रं पठितं। जनधातोः अरप्रत्ययः धातोः ठकारान्तादेशश्च भवति। जठरम् इति रूपं साधितं। ततः वचिमनिभ्यां विच्च इति अग्रिमं सूत्रं पठितं। वचमन् आभ्यां धातुभ्यां तत्र अरप्रत्ययः भवति। धातोः ठकारान्तादेशश्च भवति। वठरः मूर्खः, मठरः मुनिः शौण्डो वा। विदादित्वात् माठरः, गर्गादित्वात् माठर्यः इत्यपि भवति इति तत्र उक्तम्। ततः ऊर्जिदृणातेरलचौ पूर्वपदान्तलोपश्च इति अग्रिमं सूत्रं पठितम्। ऊर्ज इति उपपदे सति अल तत्र दृधातोः अल अपि च अच इति प्रत्ययः भवति। पूर्वपदान्तलोपश्च ज इत्येतस्य च लोपः जायते। तत्र ऊर्धरः शूररक्षसोः इति रूपं, नाम ऊर्धरः इति रूपं शूररक्षसोः अर्थयोः साधितं। ततः कृदरादयश्च इति अग्रिमं सूत्रं पठितं। कृदर इत्यादयः शब्दाः अच् प्रत्ययान्ताः अथवा अल् प्रत्ययान्ताः निपात्यन्ते। कृदरः, कुसूलः, मृदरं, सृदरः इति इमानि रूपाणि तत्र पठितानि। ततः हन्तेर्युन्नाद्यन्तयोर्घत्वतत्त्वे इति अग्रिमं सूत्रं पठितं। हनधातोः युन् इति प्रत्ययः भवति। धातोः आद्यस्य अन्त्यस्य च वर्णस्य क्रमशः घत्वं तत्त्वं च भवति। घातनः मारकः, मारकार्थः घातनः इति रूपं साधितं। ततः क्रमिगमि क्षमिभ्यस्तुन् वृद्धिश्च इति अग्रिमं सूत्रं पठितं। क्रम्यादिभ्यः एभ्यः धातुभ्यः तुन् इति प्रत्ययः भवति। धातूनाञ्च वृद्धिः जायते। क्रान्तुः पक्षी, गान्तुः पथिकः, क्षान्तुः शमकः इति इमानि तत्र उदाहरणानि साधितानि। ततः हर्यतेः कन्यन हिरच् इति अग्रिमं सूत्रं पठितं।
हर्यधातोः कन्यनिति प्रत्ययः भवति, धातोः स्थाने हिरच् इति आदेशश्च भवति, हिरण्यम् इति रूपं साधितं। ततः क्रियः पासः इति अग्रिमं सूत्रं पठितं। कृ धातोः पास इति प्रत्ययः भवति, कर्पास इति साधितं। बिल्वादित्वात् कार्पासं वस्त्रम् इति तद्धितान्तमपि रूपम् अत्र वस्त्रादिषु अर्थेषु सिद्ध्यति, कर्पासेन निर्मितं। ततः जनेस्तु रश्च इति अग्रिमं सूत्रं पठितं। जनधातोः तु प्रत्ययः, धातोः रेफान्तादेशश्च भवति। जर्तुः हस्ति योनिः वा इति अर्थः तत्र दृष्टः, योनिश्च। ततः ऊर्णादेर्डः इति अग्रिमं सूत्रं पठितम्। ऊर्णुय इति धातोः डप्रत्ययः भवति, तिलोपः भवति, टापादिकं कृत्वा ऊर्णा इति रूपं सिद्धं भवति। ततः दधातेर्यन्नुट् इति सूत्रं पठितं। धातोः यन् प्रत्ययः भवति, तस्य च नुडागमः भवति, धान्यम् इति रूपं साधितं। ततः जीर्यतेः कृन्रश्चवः इति अग्रिमं सूत्रं पठितं। जृ धातोः कृन् इति प्रत्ययः भवति, रेफस्य वकारादेशश्च भवति। जिव्रिहि इति रूपं तत्र साधितं। जिव्रिहि स्यात् कलपक्षिणोः, बाहुलकात् हलिच इति दीर्घः न भवति इति च उक्तं। ततः मव्यतेर्यलोपः मश्चापतुट्चालः इति अग्रिमं सूत्रं पठितं। तत्र मव्यतेः आलप्रत्ययः भवति, अपि च तस्य आपतुडागमः धातोः लोपः मकारश्चान्त्यादेशः। क्षन्तव्यः, धातोः यकारलोपः मकारश्च अन्त्यस्य स्थाने आदेशः भवति इति अर्थः पठितः। ममापतालो विषये इति, विषये यः बद्धः भवति सः ममापतालः इत्युच्यते। ततः ऋजेः कीनन् इति सूत्रं पठितं। ऋजधातोः कीनन् इति प्रत्ययः भवति, ऋजीक इति तत्र उदाहरणं साधितं। ऋजीकः इन्द्रः धूमश्च इति। ततः तनोतेर्डउः सन्वच्च इति अग्रिमं सूत्रं पठितं। तनधातोः डउः प्रत्ययः भवति, सन्वद्भावश्च तस्य भवति, तत्र तितउः इति रूपम् अस्माभिः साधितं चालन्यर्थे। ततः अर्भक पृथुक कपासा वयसि इति अग्रिमं सूत्रं पठितं। तत्र अर्भक पृथुक पाक एतेषां शब्दानां वयोर्थे निपातनं क्रियते, वयसि अर्थे गम्यमाने वा निपातनं क्रियते। तत्र किं किं निपात्यते इति सर्वं मूले अस्माभिः विस्तरेण पठितं। ततः अवद्यावमाधमार्वरेफाः कुत्सिते इति अग्रिमं सूत्रं पठितं। सूत्रेण अवद्य, अवम, अधम, अर्व, रेफ एते शब्दाः निपात्यन्ते। अत्र किं किं निपातितं तदपि अस्माभिः विचारितं। तदनन्तरं लीरीङोर्ह्रस्वः पुटचतरौ श्लेषणकुत्सनयोः इति सूत्रम् अस्माभिः पठितुम् आरब्धम्। अस्य पदच्छेदादिकं समासविग्रहादिकं सर्वं दृष्टम्, अर्थविचारः क्रियमाणः वर्तते। व्याख्यायां तु अर्थः अपि पठितः। मूले अर्थं पठित्वा, यद्यपि समानः एव, शब्दान्तरैः ईषत् भेदः भवति, पठित्वा नाम अर्थं पठित्वा अत्र रूपसिद्धिः अस्माभिः कर्तव्या वर्तते। तत्र नैव, इदं तु सूत्रम् अस्माभिः पठितं, सत्यम्। इदं तु समग्रम्। अग्रिमं यत् सूत्रं वर्तते तत् पठ्यमानं वर्तते, समीचीनम्। लिङ्लिङ्गोर्ह्रस्वः पुटचतरौ श्लेषणकुत्सनयोः तरौ प्रत्ययौ क्रमात् स्तः धातोर्ह्रस्वः प्रत्ययस्य पुटु इति लिप्तं श्लिष्टं रिप्रं कुत्सितं लिप्तं रिप्रम् इति रूपद्वयं साधितं, समीचीनम्। अग्रिमं यत् सूत्रं वर्तते क्लिशेरीचोपधायाः कल्लोपश्च लोनां च इत्येतद् सूत्रम् अस्माभिः
पठ्यमानं वर्तते, अग्रे पठनीयं वर्तते। अस्य तदेव व्याख्यायाम् अर्थः दृष्टः, मूलेपि अर्थविचारणं कृत्वा उदाहरणसिद्धिः अत्र कर्तव्या वर्तते। कीनाशः इति उदाहरणम् अत्र साधनीयं वर्तते इति एतावान् विषयः, एतावन्ति सूत्राणि अस्माभिः गते पाठे पठितानि। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थम् आसन्। तत्र अवतेरिति अवरक्षणादौ अधम इत्यत्राह वस्य पक्षेऽर्ध इति, अर्तेरिति ऋगतौ रिफतेरिति रिफकन्धनादिषु अस्मात् अप्रत्यय इत्यर्थः। रेफयाप्यामाधवाः निकृष्टप्रतिकृष्टार्वरेफयाप्यावमाधमाः इत्यमरः। लीरीङोर्ह्रस्वः लीङ् श्लेषणे रीङ् श्रवणे आभ्यां तप्रत्ययौ क्रमात् स्तः तस्य पुडागमः धातोर्ह्रस्वश्चेत्यर्थः। प्रकृतिप्रत्ययसमुदायेन प्रकृतिश्लेषणे कुत्सने च वाच्ये क्लिशेरीचोपधायाः क्लिशु विबाधने अस्मात् कन् स्यात्। धातोः उपधायाः ईत्वं लकारस्य लोपः नामागमश्च इति एतावत् पर्यन्तं व्याख्याभागं वयं पठितवन्तः। अयम् अस्माकं क्रमे उणादिप्रकरणस्य पञ्चमस्य पादस्य द्वितीयः पाठः प्रवृत्तः अभूत्। अधुना तावत् अस्माकं क्रमे उणादिप्रकरणस्य पञ्चमस्य पादस्य तृतीयः पाठः आरब्धः भवति। मन्ये अयम् अन्तिमः पाठः स्यात्, पश्यामः। एवञ्च तत्र सूत्रं पठ्यमानम् अस्ति एव, तस्य मूलेपि अर्थं पश्यामः। क्लिशेः कन् स्यात्, एवं खलु। तर्हि क्लिश् कन्, तस्य नकारस्य इतसंज्ञा भवति, क्लिश् का इति अवशिष्यते। उपधायाः इत्वं, वस्तुतः मूले उपधायाः इत्वम् इति परिष्करणीयं मम पुस्तके। भवतां पुस्तके यदि सम्यक् अस्ति तर्हि क्लेशो नास्ति, नाम तत्र ह्रस्वः इकारः श्रूयते, दीर्घः तत्र भवेत् इति भावः। अस्तु, तर्हि उपधावर्णः कः अस्ति? इकारः वर्तते, तस्य स्थाने दीर्घः भवति। क्लीश् का इति स्थितिः जाता। ततः किमुच्यते? लस्य लोपः, नाम धातौ यः लकारः अस्ति तस्य लोपः। तर्हि कीश् न, एवं खलु। प्रत्ययः विहितः कन्, क्षन्तव्यः, कनः प्रकृते अ इत्येव अवशिष्यते। ककारस्यापि इतुसंज्ञा भवति, एवं खलु। तर्हि क्लीश् नैव, कीश् आ, क्षन्तव्यः, कीश् आ इति जातं। लस्य लोपः नामागमश्च, धातोः नामागमः। तर्हि कीश् इति अस्ति खलु, नामः, नाम मित्वम् अस्ति, अतः ईकारात् परतः आगत्य तिष्ठति। कीनाश् कनः अवशिष्यते, कीनाश इति तत्र सिद्ध्यति। कीनाशो यमः इति अस्ति। व्याख्याता कथयति कीनाश इति कृतान्ते पुंसि कीनाशः इत्यमरः। चिन्त्यमिति मूले पश्यन्तु। कित्वफलं चिन्त्यं, नाम कन् इति अस्ति खलु, तस्य प्रत्ययस्य ककारस्य कितकरणस्य किं प्रयोजनम्? अत्र तु लघुपदगुणः इति किमपि न प्राप्यते खलु, यतः ईत्वविधानसामर्थ्यादेव ह्रस्वत्वं न भवति इति कृत्वा
तस्य प्राप्तिरेव न भवति। व्याख्याता अपि तदेव कथयति, उपधायाः ईत्वविधिसामर्थ्यादेव गुणो न भविष्यति इति भावः। सम्यक् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। ततः अग्रे सूत्रं भवति, अश्नोतेराशु कर्मणि वरट् च। तत्र अश्नोतेः इति पञ्चम्यन्तम्, आशु कर्मणि इति सप्तम्यन्तं भवति, वरट् इति प्रथमान्तं भवति, च इति अव्ययपदं भवति। आशु च इदं कर्म च, आशु कर्म, आशु नाम शीघ्रं। व्याख्याता सूत्रार्थं कथयति। तत्र मूले उक्तं खलु, पश्यन्तु, चकारात् उपधायाः ईत्वं तदपि अत्र स्वीक्रियते। अस्तु, सूत्रार्थं कथयति व्याख्याता, अशु व्याप्तौ अस्मात् वरट् स्यात्। एवं खलु, उपधायाः ईत्वं च आशुकर्मणि वाच्ये। सम्यक् रूपं साध्यते ईश्वर इति। तर्हि अश् वरट् वर, ततः उपधायाः नाम अकारः उपधः भूतः भवति, तस्य ईत्वम्, ईश् वर ईश्वर इति सिद्धम्। यद्यपि वयं प्रकारान्तरेणापि अष्टाध्याय्याम् एतं शब्दं साधयामः, स्थेशभासकसो वरच्, स्थेशभासपिसकसो वरच् इति। परन्तु तत्र ईशधातुः ऐश्वर्यार्थकः भवति। अत्र धातुभेदः वर्तते, ईषद अर्थभेदः गच्छति, परन्तु नाम उभयथापि प्रकारेण ईश्वरस्य सिद्धिः तु भवितुम् अर्हति। ईश्वरगुणोपेतः अर्थः तु उभयत्रापि लभ्यते। व्याख्याता कथयति, ईश्वरः हि प्रार्थितः सन् वरादिकं शीघ्रं दातुं शक्तो भवति इति भावः। नाम कर्मानुसारं यच्छति वरं, फलं वा। अतः एतादृशी व्युत्पत्तिः अपि अत्र अस्माभिः ज्ञातव्या। अस्तु, अग्रे सूत्रं भवति, चतेरुरन् इति। तत्र चतेः इति पञ्चम्यन्तं भवति, उरन् इति प्रथमान्तं भवति। व्याख्याता सूत्रार्थं कथयति, चते याचने एदित् वर्तते, अस्मात् उरन् स्यात्। उरनिन् अकारः उच्चारणार्थकः, उर् इत्येव अवशिष्यते इत्यर्थः। अग्रे कथयति व्याख्याता, नकार इति चत्वार इति चतुरनुडुहोरामुदात्तः, सा च व्यवस्था शब्दाधिकारप्रकरणे सुष्ठु पठिता। चत्वारः स्त्रियां चेत् चतस्र इति आदेशः भवति, नपुंसकलिङ्गे चत्वारि, नित्यबहुवचनान्तः अयं शब्दः। सम्यक् अग्रे सूत्रं भवति, प्राततेररन् इति। क्वचित् प्रेततेररन् इत्यपि पाठभेदः दृश्यते। अस्तु, तत्र प्राततेः इति पञ्चमी विभक्तेः एकवचनान्तं भवति, अरन् इति प्रथमाविभक्तेः एकवचनान्तं भवति। व्याख्याता सूत्रार्थं कथयति, प्रपूर्वात् अतः सातत्यगमने, क्षन्तव्यः, अथ सातत्यगमने इत्यस्मात् अरन् प्रत्ययः भवति। अरनि अकारः उच्चारणार्थः, नाम अर् इत्येव अवशिष्यते इति भावः। प्रेततेररन् इति यदि अस्ति तर्हि प्रे नाम प्रे उपपदे, अतेः नाम अत धातोः अरन् इति प्रत्ययः भवति इति वा अर्थः तत्र द्रष्टव्यः। अतः प्र अत् प्रात् सवर्णदीर्घः भवति, अरन् प्रत्यये प्रात् अर् प्रातर् विभक्तिकार्ये कृते प्रातः इत्यादिकं सिद्ध्यति, क्षन्तव्य इति रूपं सिद्ध्यति। व्याख्याता कथयति, प्रातरिति स्वरादिपाठात् अव्ययत्वम्, स्वरादिगणे पठ्यते, अतः अव्ययत्वम् अस्य भवति इति भावः। अग्रे
रूपं भवति। अमेस्तुट् च इति क्षन्तव्यः सूत्रं भवति। अमेस्तुट् च अमेः इति पञ्चम्यन्तं तुट् इति प्रथमान्तं च इति च अव्ययं भवति। प्राततेररन् इत्यतः अरन् इत्यनुवर्तते। सूत्रार्थः उच्यते व्याख्यात्र अमगत्यादिषु अस्मात् अरन् स्यात् तस्य तुडागमश्च इति। तर्हि अम् अर तस्य तुडागमः अम् तर मकारस्य अनुस्वारः परसवर्णत्वेन नकारः लभ्यते। अन्तर् इति जायते। कोऽर्थः? मध्यम्। अन्तर्मध्यं नाम मध्यस्य नामान्तरम् इदं भवति। अन्तः तद्रेफस्य विसर्गः भवति। अन्तः इति सिद्ध्यति। इदमपि अव्ययम् अस्ति। अस्तु, तद् स्वरादिषु पाठसामर्थ्यात् अव्ययत्वं भवति। तदुल्लेखः अत्र न कृतः, परन्तु अव्ययत्वम् अस्य प्रसिद्धं वर्तते। अस्तु, अग्रे सूत्रं भवति मूले व्याख्यायाञ्च दहेर्गो लोपो दश्चनः इति। तत्र दहेः इति पञ्चम्यन्तं, गः इति प्रथमान्तं, लोपः इति प्रथमान्तं, दः इति षष्ठ्यन्तं, च इति अव्ययं, नः इति प्रथमान्तं भवति। व्याख्याता सूत्रार्थं कथयति दः भस्मीकरणे अस्मात् गप्रत्ययः धातोः अन्त्यस्य लोपः। एवं खलु? दकारस्य नकारश्च। तत्र नगः इति रूपं साधनीयं वर्तते। तत्र दः ग हकारस्य लोपः द ग दकारस्य नकारः न ग नगः इति रूपम् अत्र सिद्ध्यति। पर्वतः, वृक्षः, हस्ती, सूर्यः इत्यादयः बहवः अर्थाः नगशब्दस्य भवन्ति। धातूनां तु अनेकार्थत्वात् अर्थनिर्वहणं कर्तव्यम्। अस्तु, अग्रे सूत्रं भवति। व्याख्याता इङ्गितं करोति सिचेः संज्ञायां। मूले सूत्रं पश्यामश्चेत् सिचेः संज्ञायां हनुमौ कश्च इति व्याख्याता तत्र सूत्रार्थं कथयति शिचक्षरणे अस्मात् कप्रत्ययः सिच् क धातोरन्त्यस्य हकारादेशः सिह् ह नुं स्यात् सिन् ह अ कप्रत्ययस्य अ अवशिष्यते। नकारस्य अनुस्वारः सिंह इति जायते। तदेव मूले कथयति सिञ्चतेः कप्रत्ययः हकारादेशो नुं च स्यात् सिंहः इति रूपं सिद्धम्। सम्यक्। अग्रे सूत्रं भवति व्याङिघ्रातेश्च जातौ इति। व्याङि इति सप्तमी विभक्तेः एकवचनान्तं भवति। घ्रातेः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। च इति अव्ययं भवति। जातौ इति सप्तमी विभक्तेः एकवचनान्तं भवति। सिचेः संज्ञायां हनुमौ कश्च इति सूत्रात् कः इत्यनुवर्तते। व्याख्याता सूत्रार्थं कथयति वि आङ् व्याङि अर्थात् तत्र वि आङ् इत्यनयोः समासः वर्तते। वि आङ् इत्युपसर्गे उपपदे उपसर्गद्वये उपपदे घ्रागन्धोपादाने इत्यस्मात् कप्रत्ययः स्यात् जातौ वाच्यायां। तर्हि व्याघ्रा का कथयति व्याघ्र इति कित्वा धातो लोपिति चेत् त्या लोपः नाम आ इत्यस्य लोपः भवति। व्याघ्र अव्याघ्र इति सिद्ध्यति। जातेरस्त्रीविषयादयो पदहात् इति चेत् स्त्रियां चेत् व्याघ्री इति स्यात्। सम्यक्। ततः अग्रे सूत्रं दृश्यते हन्ते रच् घुर्च।
हन्तेः इति पञ्चम्यन्तम्, अच् इति प्रथमान्तं, घुर् इति प्रथमान्तं, प्रथमाकं, च इति च अव्ययपदं भवति। सूत्रार्थः व्याख्यात्र उच्यते हनहिंसागत्योः अस्मात् अच् प्रत्ययः धातोर्घुरादेशश्च भवति। तर्हि हन् अचः अवशिष्यते। धातोः घुरादेश, घुर् आदेशे अकारः उच्चारणार्थकः। लघुपदगुणः भवति घोरम् इति रूपं सिद्धं भवति। भयानकं, भीषणम् इति अर्थः। व्याख्याता कथयति लघुपदगुणः अस्तु। अग्रे सूत्रं भवति क्षमेरुपधालोपश्च इति। तत्र क्षमेः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। उपधालोपः इति प्रथमान्तं भवति। च इति अव्ययपदं भवति। उपधायाः लोपः उपधालोपः। सम्यक्। तत्र अर्थ उच्यते। मूले पश्यामः। क्षमौषसहने अस्मात् अच् प्रत्ययः धातोः उपधायाः लोपश्च इत्यर्थः। एवं खलु इति भवति। लक्ष्यं तु वर्तते क्षमा इति। मूले उक्तं खलु चादच् इति, नाम घुर् हन्तेरच् घुर् च इत्यतः तस्य अनुवृत्तेरिति भावः। तर्हि क्षमौष इत्येतस्य क्षम् इति अवशिष्यते। अच् प्रत्ययः उपधायाः लोपश्च। उपधावर्णः कः अस्ति? तत्र अकारः वर्तते। क्षम् इत्यत्र मकारात् प्राक्तनः अकारः, तस्य लोपः। अतः क्ष्म अदन्तलक्षणे टापि सति क्षमा इति सिद्ध्यति। मम पुस्तके मूले दोषः अस्ति। तत्र क्ष इत्यत्र अकारः दृश्यमानः वर्तते, सः वारणीयः। अतः सः हल् एव भवतु। क्ष्मा इत्येव रूपं वर्तते। व्याख्याता कथयति क्षमावनिर्मेदिनी, क्ष्मा अवनिर्मेदिनी। ओहो, मही इत्यमरः पृथिव्याः इदं नाम भवति। क्ष्मा अवनिः मेदिनी, क्ष्मावनिर्मेदिनी, मेदिनी मही इत्यमरः। अस्तु। अग्रे सूत्रं भवति तरतेर्ड्रिः इति। तरतेः इति पञ्चम्यन्तं भवति। ड्रिः इति प्रथमान्तं भवति। एवं खलु सूत्रार्थः उच्यते व्याख्यात्र तृप्लवनसन्तरणयोः अस्मात् ड्रिः स्यात्। एवं खलु। तर्हि ड्रि इत्यस्य रि इति अवशिष्यते। डित्वा टिलोपः, तदेव व्याख्याता कथयति त्रिरिति डित्वा टिलोपः। अतः त्रि इति सिद्ध्यति। कथयति तस्य नित्यं बहुवचनान्तत्वादाः त्रय इति। मूले त्रयः, त्रीन् इति। त्रेस्त्रयादेशः च अस्माभिः पठितः नैव। अत्र तु आमां त्रयादेशः भवेदेव खलु। पूर्वं व्यवस्था पठिता अस्ति किल। अन्यथा यणापत्तिः स्यात्। त्र्य इति किमपि अनिष्टं रूपं स्यात्। अस्य शब्दस्य सर्वापि रूपसिद्धिः शब्दाधिकारप्रकरणे अस्माभिः विस्तरेण कृता वर्तते। सम्यक्। त्रीन् इति द्वितीयविभक्तेः बहुवचने, नाम बहुवचनान्तानि, नित्यबहुवचनान्ता एव अस्य वर्तते। अन्यानि चापि रूपाणि अत्र भवन्ति सर्वासु विभक्तिषु। अग्रे सूत्रं भवति ग्रहेरनिः इति। ग्रहेः इति पञ्चम्यन्तम्, अनिः इति प्रथमान्तम्। सूत्रार्थं कथयति व्याख्याता
ग्रह उपादाने अस्मात् अनि प्रत्ययः। ग्रहणिः अणत्वञ्च भवति अटकुवाङ् इत्यनेन ग्रहणिः। व्याख्याता कथयति ग्रह उपादाने अस्मात् अनि प्रत्ययः। अस्तु, ग्रहणिरिति अटकुवाङ् इति अणत्वम्। अस्तु, कृदिकाराद ङीष् इति मूले उक्तं खलु, ङीष् ग्रहणी व्याधिभेदः कथयति व्याख्याता कृदिकारादक्तिनः इत्यनेन ग्रहणी रुक् प्रवाहिका इत्यमरः अतिसाररोगः निर्जलीकरणं जायते खलु, पुनः पुनः शौचेन अन्तः विद्यमानं सर्वं निर्गच्छति, तस्य कृते उच्यते ग्रहणिः अथवा ग्रहणी व्याधिभेदविशेषः। अग्रे सूत्रं भवति प्रथेरमच् इति। प्रथेः इति पञ्चम्यन्तं भवति, अमच् इति प्रथमान्तं भवति। व्याख्याता कथयति प्रथप्रख्याने अस्मात् अमच् स्यात्, प्रथम इति रूपम् एवं खलु। तर्हि प्रथमः प्रथमा प्रथमम् अथवा प्रथमः प्रथमौ प्रथमाः इत्यादीनि रूपाणि श्रूयन्ते खलु। नाम पूर्णार्थः अत्र यद्यपि तस्य निर्देशः न कृतः, परन्तु तद्वत् पूर्णार्थे प्रयोगः अस्य भवति, यथा द्वितीयः तृतीयः पञ्चमः तद्वत्। अग्रे सूत्रं भवति चरेश्च इति। चरेः इति पञ्चम्यन्तं, च इति अव्ययपदं भवति। तत्र प्रथेरमच् इत्यतः अमच् इति अनुवर्तते। व्याख्याता कथयति चरगतिभक्षणयोः अस्मात् अमच् स्यात्। चर अम चरम। व्याख्याता कथयति प्रतिचरिभ्याम् इति एकयोगः एव कर्तुं शक्यः। नाम सूत्रद्वयस्य प्रयोजनं नास्ति इति भावः। अस्तु, चरमः अन्तिमार्थे अयं प्रयोगः सिद्ध्यति। एवञ्च चरमं सूत्रम् इदानीम् अस्माभिः पठ्यते उणादिप्रकरणस्य। तत्र सूत्रं भवति मङ्गेरलच् इति। मङ्गेः इति पञ्चम्यन्तं भवति, अलच् इति च प्रथमान्तं भवति। सम्यक्। तत्र इदित्वान् नुम् इति भवति। व्याख्याता कथयति मगिर्गत्यर्थः अस्मात् अलच् प्रत्यय इत्यर्थः। मङ्गलमिति धातोः इदित्वात् नुम्, मूलेपि मङ्गलमिति रूपं दत्तं खलु। अर्थान् कथयति श्वश्रेयसं शिवं भद्रं कल्याणं मङ्गलं शुभम् इत्यमरः इति। एतावन्तः अर्थाः अस्य भवन्ति। अग्रे कथयति व्याख्याता इति सिद्धान्तकौमुद्यां बालमनोरमाख्यायाम् उणादिषु पञ्चमः पादः समाप्तः इति। तत्र मूले च कथयति इत्युणादिषु पञ्चमः पादः। अपि च एवञ्च पञ्चपादी एषा उणादीनां सम्पन्नतां गता। कौमुद्यां पञ्चपादीपाठः वर्तते, क्वचित् दशपादीपाठः अपि उपलब्धः अस्ति। उणादिप्रकरणानां पाठभेदः तत्र भवति, अतः सोऽपि ज्ञातव्यः भवेत्। यद्यपि तदिह ग्रन्थेनोक्तम् इति कृत्वा न विचार्यते, परन्तु भवन्तः प्रकारान्तरेण व्याकरणस्य ऐतिह्यं यदि पश्यन्ति, व्याकरणशास्त्रस्य इतिहासग्रन्थः पण्डितयुधिष्ठिरमीमांसकवर्यैः प्रणीतः, तत्र पठ्यते यदि अवश्यम् अनुसन्धेयाः विषयाः बहवः उपलब्धाः भवन्ति। एवञ्च मित्राणि, अद्यतनपाठः इदम् अद्यतनप्रकरणम् अत्रैव उपसंह्रियते। तृतीयः एषः अन्तिमः पाठः उणादिप्रकरणस्य पञ्चमस्य पादस्य अस्माकं क्रमे सम्पन्नः अभूत्। प्रकरणं चेदं सम्पन्नतां गतं।
मङ्गलं कुर्मः श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहरदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। अग्रिमे पाठे अग्रिमं प्रकरणम् आदाय पुनः उपस्थिताः भविष्यामः। नमः सर्वेभ्यः श्रोतृभ्यः।